श्रीमद्भागवतं चतुर्थस्कन्धः अद षोडशोऽध्यायः। मैत्रेयो उवाच इति ब्रुवाणं नृपतिं कायकामुनिचोदिताः दुष्टुवस्तुष्टमनसस्तत्त्वागमृतसेवया नालं वयं ते महिमानुवर्णने यो देववर्यो अवददारमायया वेनाङ्गजातस्य च पौरुषाणि ते वाचस्पतीनाम् अभिबभ्रमुर्धियग अदाप्युदारस्रवश्च मृदुर्करेः कलावधारस्य कदामृताधृताः यदोपदेशं मुनिभिः प्रचोदिताः श्लाघ्यानि कर्माणि वयं विदन्महि एष धर्मप्रदां श्रेष्ठो लोकं धर्मेऽनुवर्धयन् गुप्ता स धर्मषेदूनां शास्ता तत्परिबन्धिनाम् एष वै लोकबालानां बिभर्त्येकस्तनोन्दनुः काले काले यदा भागं लोकयोरुभयोर्हितं वशुकाल उपादत्ते काले चायं विमुञ्चते समसर्वेषु भूतेषु प्रदभन् सूर्यवद्विभुः दिदिक्षति अक्रमं वैन्य उभर्या अग्रमतामपि भूतानां करुणशस्पदार् दानां क्षितिवृद्धिमान् देवे वर्षत्यसौ देवो नरदेव वपुर्हरिके कृच्छ्रप्राणा प्रजाकेश राक्षस्यात् अञ्जसेन्द्रवत् आभ्याय यत्यसौ लोकं वदनामृतमूर्तिना शानुरागावलोकेन विशदस्मितचारुणा अव्यक्तवर्त्मैष निकूटकार्यो गम्भीरवेदो उपकुब्धविद्दग अनन्दमाहात्म्यगुणैकदामा मृदुप्रचेदा इव संवृतात्मा दुराशतो दुर्विषग आषण्णोऽपि विदूरवत् नैवाभिवपितं शक्यो वेनारण्युद्धितो नलक अन्तर्बहिश्च भूताना पश्यन् कर्माणि चारणैः उदासीन इवात्यक्षो वायुरात्मेव देहिनां नादण्ड्यं दण्डयत्येष सुधमात्मद्विषामपि दण्डयत् आत्मजम् अभिदण्ड्यं धर्मपते स्थितः अस्य प्रतिगतं चक्रं ब्रूतोरणमास आसलाचलात् वर्तते भगवान् नर्गो यावद्दपदि गोकनैः रञ्जयिष्यते यल्लोकमयमात्मविचेष्टितैः अदामुमागोराजानं मनोरञ्जनकैः प्रजाः दृढव्रत सत्यसन्धो ब्रह्मण्यो वृद्धसेवकः शरण्य सर्वभूतानां मानदो दीनवत्सलः मातृभक्ति परस्त्रेषु पत्न्यामर्त इवात्मनः प्रजाशो पितृवस्निग्ध किङ्करो ब्रह्मवादिना देहिनामत्मवद्पृष्टे सुकृतां नन्दिवर्तनः मुक्तसङ्गप्रसङ्गोऽयं दण्डपाणिरसाधुषु अयं तु साक्षात्